इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टः इति अत्र आद्यं नाम प्रियः इत्यर्थः। अयं भगवान् परमानंद स्वरूपः भवति, आत्मस्वरूपः भवति। आत्मा तु सर्वेषां प्रियः भवति इत्यतः इष्टः इति भगवान् स्तूयते। इष इच्छायाम् इति धातुः कतप्रत्ययः इष्ट इति शब्दः लभ्यते। पूजितः पूजितः इत्यर्थः भवति। अथवा यज धातोः कतप्रत्ययः तर्हि यागेन आराधितः इत्यर्थेपि इष्टः इति शब्दः निष्पादयितुं शक्यते। इष्टाय नमः इति चतुर्थ्याम्। अनन्तरम् अविशिष्टः इति द्वितीयं नाम। इष्टो विशिष्टः इत्यस्ति, तत्र अविशिष्टः इति द्वितीयं नाम। अविशेषेण सर्वेषाम् अन्तर्यामितया स्थितत्वाद् अविशिष्टः इति तत्र व्याख्यानम्। अविशेषेण स्थितः सर्वेषाम् अन्तर्यामितया अविशेषेण कमपि विशेषं विना। गीतायाम् उक्तं भगवता न मे द्वेष्योऽस्ति न प्रियः इति। समोहं सर्वभूतेषु इत्युक्तरीत्या समभावेन समदृष्टिं स्वीकृत्य सर्वान्तर्यामि भावेन स्थितः भगवान् अविशिष्टः इत्युच्यते इति। अथवा भगवतः वास्तविकं स्वरूपं निर्गुणं स्वरूपम् इति वेदान्त वाक्येषु पठ्यते, उपनिषत्सु पठ्यते। तस्मात् तेनाभिप्रायेणापि इदं पदं प्रयोक्तुं शक्यते। अविशिष्टः विशेषणैः रहितः विशेषणशून्यः इति। निर्धर्मके वस्तुनि निर्गुणे वस्तुनि किमपि विशेषणं न भवितुमर्हति। तस्मात् सर्वैरपि विशेषणैः रहितः निर्विशेषः भगवान् इत्यभिप्रायेण अविशिष्टः इति स्तूयते। अविशिष्टाय नमः। विशिष्टः इत्यत्र वि पूर्वकात् शिषधातोः कृतप्रत्ययः विशिष्टः इति पदं लभ्यते। न विशिष्टः अविशिष्टः इति नञ् समासः ततः परं कर्तव्यः। अविशिष्टाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं शिष्टेष्टः इत्यत्र पूर्ववदेव शिषधातोः कृतप्रत्यये कृते शिष्टाः शिष्टः इति पदं लभ्यते। शिष्टशब्देन महापुरुषाः उच्यन्ते, सज्जनाः। शिष्टाः नाम सज्जनाः इत्यर्थः, तत्त्वज्ञानिनः इत्यर्थः। तर्हि शिष्टानाम् इष्टः शिष्टेष्टः इति एकः अर्थः लभ्यते। शिष्टैः इष्टः इति वा शिष्टेष्टः सज्जनैः आराध्यः भगवान् इत्यस्मिन् अर्थे पदं भवति। अथवा शिष्टश्चासौ इष्टश्च इति शिष्टेष्टः इति कर्तुं शक्यते। भगवान् शिष्टश्च भवति, सर्वेषाम् इष्टश्च भवति इति कृत्वा शिष्टश्च असौ इष्टश्च इष्टेष्टः इति कर्मधारयं कृत्वापि इदं पदं सम्पादयितुं शक्यते। शिष्टेष्टाय नमः। अनन्तरं शिखण्डी इति। शिखण्डी अत्र शीन् धातुः ततः ख प्रत्ययः, तेन शिखा इति शब्दो लभ्यते। शिखाभिः दयते चलति इति शिखण्डः इत्युक्ते पिञ्छः इत्यर्थः। भगवतः कृष्णस्य शिरसि विद्यमानः मयूरपक्षिणः मनोहरः अवयवविशेषः पिञ्छः यः वर्तते स एव शिखण्डः। शिखण्डशब्दस्य स एव अर्थः। सः शिखण्डः अस्य अस्ति इति शिखण्डी इति। यतः भगवान् गोपानां वेषं धृत्वा बाललीलाम् अकरोत् इति प्रसिद्धमस्ति। गोपानां वेषभूषादौ इदमेकं भूषणत्वेन धार्यते तैः। भगवान् अपि तथैव वर्ण्यते, कृष्णभावेन अवतीर्णः भगवान् तथैव वर्ण्यते इति कृत्वा शिखण्डः अस्य अस्ति इति शिखण्डी इति इनि प्रत्ययः। शिखण्डिने नमः इति चतुर्थ्यां प्रयोक्तव्यम्। तदनन्तरं नाम नहुषः इति। नह्यति इति नहुषः। मायया भूतानि नह्यति इति नहुषः। नः बन्धने
इति धातुः ततः उषच् प्रत्ययः तदानीं नहुषः इति शब्दो लभ्यते। सर्वाणि भूतानि नह्यति। नह्यति इत्युक्ते बन्धनं करोति, भूतानां बन्धनं करोति। नः बन्धने इति धातुः खलु, सः बन्धनं करोति इति। अस्मिन् संसारे पतितानां सर्वेषामपि भूतानां स्वस्वकर्मादि सम्बन्धेन बन्धनं भगवता कृतं वर्तते। इदञ्च बन्धनं कयाचित् विधया अस्माकं हितायापि कल्पते, कस्मिंश्चिदंशे क्लेशं च जनयति। तथा विधः अयं संसारः अनुवर्तमानो वर्तते। अस्य संसारबन्धनस्य कर्तापि भगवान् एव इत्यभिप्रायेण भगवान् नहुषः इति स्तूयते। अनन्तरं वृषः इदं पदं बहुवारम् आगतं। वर्षणात् वृषः, कामानां वर्षणात् वृषः, वृषधातोः कप्रत्ययः, वृषाय नमः इति। ततः परं क्रोधः, क्रुधकोपे इति धातुः, घञ् प्रत्ययः, क्रोधः इति पदं भवति। क्रोधं हन्ति इति क्रोधः, क्रोधः इति दीर्घं। क्रोधं हन्ति इति क्रोधः, क्रोधं नाशयति। बहूनाम् असुराणां क्रोधं नाशितवान् भगवान् यथोचितं, कदाचित् तत्त्वोपदेशद्वारा, कदाचित् युद्धादिद्वारा, कदाचित् संहरणेन वा तदीयं कोपं नाशयति भगवान्। क्रोधं हन्ति इति क्रोधः। हन्त धातोः क्विप् प्रत्ययः, अनुधातोः क्विप् प्रत्ययः, क्रोधः इति शब्दो जायते। क्रोधघ्ने नमः इति प्रयोक्तव्यम्। अनन्तरं क्रोधकृत्, अत्रापि क्रुधधातोः घञ् प्रत्यये क्रोधशब्दं कृत्वा क्रोधं करोति इति क्रोधकृत्। कृञ् धातोः क्विप् प्रत्ययः, क्रोधकृते नमः, क्रोधं कृतवान् भगवान् स्वयम् इति तु पुराणकथायाम् अवगन्तव्यं। क्रोधकृत्। ततः परं कर्ता इति जगतः समग्रस्य कर्ता भवति भगवान् जन्माद्यस्य यतः इत्युक्तं। तर्हि जगत्कर्तृत्वात् कर्ता। कृञ् धातोः तृच् प्रत्ययः, कर्ता इति, कर्त्रे नमः इति प्रयोक्तव्यम्। अनन्तरं विश्वबाहुः इति पदं। विश्वम् इति शब्दस्तु बहुवारम् उक्तः। विश्वम् इति शब्दं कृत्वा विश्वेषां बाहवः अस्यैव वर्तन्ते इति अयं भगवान् विश्वबाहुः। इदं पदं सहस्राक्षः, सहस्रपात् इत्यादि शब्दानां व्याख्यानं यथा कृतं तद्वद् व्याख्यानं कर्तव्यम्। विश्वशब्दस्य सर्वम् इत्यर्थः। तर्हि सर्वेषां ये केचन बाहवः सन्ति ते विश्वरूपस्य भगवतः एव बाहवः इत्येवं कल्पनं वर्तते विराट् पुरुषस्य। तेन अभिप्रायेण पदं योजनीयं। विश्वेषां सर्वेषां बाहवः अस्यैव इति भगवान् विश्वबाहुः। विश्वबाहवे नमः इति चतुर्थ्यां प्रयोक्तव्यं। महीधरः इति अन्तिमं नाम। अत्र महधातोः अच् प्रत्यये मही इति पदं भवति, अथवा इन् प्रत्ययः, तदानीमपि मही इति शब्दो जायते। भूमिः इत्यर्थः। मह्याः पृथिव्याः धरः, महीधरः। वराहरूपेण पृथिव्याः समुद्राद् उद्धरणं कृतवान् भगवान् इति पुराणकथा प्रसिद्धिः। तदादाय महीधरः इति भगवतः नाम दातुं शक्यते। अथवा मह्याः भक्तैः कृतायाः पूजायाः धरः, आराधनायाः धरः, आराधनायाः स्वीकर्ता इत्यर्थे महीधरः इति पदं निरूपयितुं शक्यते। महीधराय नमः इति चतुर्थ्यां प्रयोक्तव्यम्।